Chapter 2, Sloka 13. Dehino'smin yata dehe, Dehino'smin yata dehe, Dehino'smin yata dehe, Kaumaram yauvanam jara, Kaumaram yauvanam jara, Kaumaram yauvanam jara, Dehino'smin yatha dehe, Kaumaram yauvanam jara, देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा, देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा, देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा, देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरप्राप्तिः, तथा देहान्तरप्राप्तिः, तथा देहान्तरप्राप्तिः, धीरस्तत्र न मुह्यति, धीरस्तत्र न मुह्यति, धीरस्तत्र न मुह्यति, तथा देहान्तरप्राप्तिः, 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 धीरस्तत्र न मुह्यति। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा, तथा देहान्तरप्राप्तिः, धीरस्तत्र न मुह्यति। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.